ஸ்ரீ குருபியுமக அனைவருக்கும் நமஸ்காரம் இன்று வெள்ளிக்கிழமையுடன் பங்குனி உத்திரம் இணைந்துள்ளது மிக மிக விசேஷம் நாம் வேதாந்த தேசிகர் இயற்றிய சகல சம்பத்துக்களுடன் ராஜயோகம் தரும் ஸ்ரீ ஸ்துதி பாராயணம் செய்யலாம் இதை நித்தியமும் பாராயணம் செய்வதால் தாரித்யம் விலகி ஆயுள் ஆரோக்கியம் ஐஸ்வர்யம் ஸ்ரீ மகாலட்சுமின் கட்டாட்சம் முதலியவர்களும் கிடைக்கும் ஒரு பங்குனி உத்தரத்தில் ஸ்ரீரங்கம் கோவிலில் தெய்வீக தம்பதிகளான ஸ்ரீ ரங்கநாதர் மற்றும் ஸ்ரீ ரங்கநாயகி தாயார் முன் ஸ்ரீ வைஷ்ணவத்தின் மகா ஆச்சாரியரான ஸ்ரீ ராமானுஜரன் ஏற்றப்பட்டது ஸ்ரீரங்க இது அர்த்தத்தை விரிவாக விவரிக்கும் புகழ்பெற்ற கத்திய வடிவில் உள்ள ஒரு பிரார்த்தனை இதை இந்த பங்குனி உத்தர தினத்தில் சேர்த்து சேவை போது ஸ்ரீரங்கத்தில் சொல்வது வழக்கம் கத்தியத்யம் என்ற மூன்று கத்தியமுமே படிப்பார்கள் இந்த பங்குனி உத்தர நாளில் நாமும் அதை பாராயணம் செய்ய பெருமாள் தாயார் அனுகிரகத்தால் சுப தடைகள் விலகும் மனோ விருப்பங்கள் நிறைவேறும் குடும்பத்தில் மகிழ்ச்சி பெருகும் மேலும் பங்குனி உத்திரம் முருகனுக்கு மிக விசேஷம் நாம் இந்த தினத்தில் முருகப்பெருமானை பிரார்த்தித்து தடைகள் எல்லாம் போக்கி காரியத்தில் ஜெயத்தை தரும் கல்வி

प्रतितविभवां मङ्गळं मङ्गलानां वक्षःपीति मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकप्रार्थिनी प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये मानातीतप्रतितविभवां मङ्गळं मङ्गलानां वक्षःपीठीं मधुविजयिनी भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमप्रार्थिनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये आविर्भाव कलशजलदावध्वरे वापि यस्या स्थानं यस्य सरसि जवनं विष्णुवक्षस्थलं वा भूमा यस्य भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैरणवधिगुणा स्तूयसे सा कथं त्वं स्तोतव्यत्वं दिशति भवति देहिभिस्तूयमाना तामे वत्वा तो तु माशं समानः सिद्धारम्भः सकलभुवन श्लाघनीयो भवेयम् सेवापेक्षा तव चरणयो श्रेयसे कस्य न स्यात् यत्सङ्कल्पाद् भवति कमले यत्र जन्मस्तेम प्रलय रचना जङ्गमाजङ्गमाणाम् तत्कल्याणं किमपि यमिनां एकलक्ष्यम् पूर्णम् तेजस्फुरति भवति पादलाक्षारसाङ्कम् निष्प्रत्यूह प्रणयघटितम् देवि नित्यानपायम् विष्णुस्त्वम् चेत्यनवधि गुणम् द्वन्द्वमन्योन्यलक्ष्यम् शेषश्चित् ं विमलमनसा मौलयश्च श्रुतीनां सम्पद्यन्ते विहरणविधौ यस्य शय्या विशेषाः उद्देश्यत्वं जननि भजतो रुज्जितोपाधिगन्धम् प्रद्यग्रूपे हविषि युवयोर्येकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणः नावच्छेदम् भजति महिमा नर्तयन्मा न सम्नः पश्यन्तीषु श्रुतिषु परितः सूरि सार्धम् मध्ये कृत्य त्रिगुणफलकं निर्मितस्तानभेदम् विश्वाधीशप्रणयिनि सदा विभ्रमद्युतवृत्तौ ब्रह्मेशाद्या ददति युवयोरक्षसारप्रचारम् अस्येषाणा त्वमसि जगतः संश्रयन्ति मुकुन्दम् लक्ष्मीः पद्मा जलदितनया विष्णुपद्मेन्दिरेति यन्नामाणि श्रुतिपरिपणान् एवमावर्तयन्तः नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे मे वाहु कतिचिदपरे त्वत्प्रियं लोकनाथम् किं तैरन्तः कलकमलिनः किञ्चिदुत्तीर्यमग्नैः त्वत्संप्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नख आपन्नार्तिप्रशमनविदौ बद्धदीक्षस्य विष्णोः चक्युस्त्वां प्रियसहचरीम् ऐकमत्योपपन्ना प्रादुर्भावैरपि समतनुः प्राद्वमन्वीयसे त्वं दूरोत्क्षिप्तैरिव मधुरता दुग्धराशिस्तरङ्गैः दत्ते हरिमरकते तावकी मूर्तिराध्या तन्वी यस्यां गच्छन्त्युदय विलयै नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात्कुसुमधनुषः किं करो मे रुदन् वा यस्यां नित्यं नयनशतकैर्येकलक्ष्यो महेन्द्रकपद्मेतासां परिणतिरसौ भावलेशैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्बोराशेरधिगतसुधा संप्लवादुत्थितां त्वां पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भ कनकलशैः अभ्यषिञ्चन् गजेन्द्राः आलोक्य त्वाम् अमृतसहजे विष्णुवक्षस्तलस्ताम् शापाक्रान्ता शरणमगमन् सावरोदा सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकार स्थिरसमुदयाम् सम्पदम् निर्विशन्ति आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः अम्बोजानामुषसि मिषताम् अन्तरङ्गैरपाङ्गैः यस्याम् यस्याम् दिशि विहरते देवि दृष्टिस्त्वदीया तस्यां तस्यामखमखमिकां तन्वते सम्पदो गाः योगारम्भ त्वरितमनसो युष्मदैकान्त्ययुक्तम् धर्मं प्राप्तुं प्रथममिहये धारयन्ते धनायाम् तेषाम् भूमेर्दनपतिगृहात् अम्बरादम्बुदेर्वा दारा निर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसाधारयन्तः छत्र छाया सुभगशिरसश्चामरस्मेर पाश्वा श्लाघाशब्दश्रवणमुदिता स्रग्विनः सञ्चरन्ती भूरीकर्तुं कुशलमखिलं जेतुमादीन रातीन् दूरीकर्तुं दुरितनिवहं दूरी त्यक्तुमाद्याम मा विद्याम् अम्बस्तम्भावकजन ग्रामसीमान्तरेखाम् आलम्ब न्ते विमलमनसो विष्णुकान्ते दयान्ते जाताकाङ्क्षा जननि युवयोर्येकसेवाधिकारी मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गः प्रशमनफलं वैदिकं धर्मसेतुम् सेवे देवित्रिदशमहिला मौलिमालार्चितन्ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्निषण्णमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः साणु कटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मे तापत्रयविरचिते गाढतप्तं क्षणं आकिञ्चन्यग्लपितमणगैरार्द्रयेतः कटाक्षैः सम्पद्यन्ते भवभयतमे बाणवस्त्वत्प्रसादा भावा सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वामहमिह यत शीतलोदारशीला भूयो भूयो दिशसि महता मंगलानां प्रबन्धान् माता देवि त्वमसि भगवान् वासुदेवः पितामी जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानामविकलनिधिः कापि कारुण्यसीमा नित्या निगमवचसा मौलिमन्दारमाला सम्पद् दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमाणं प्रजानां सरसिजनिलया स्तोत्रम् एतत् पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिज स्तोत्रम् एतत् पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति कवितार्किकसिंहाय कल्याणगुणशालिनी श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः इति श्रीवेदान्तदेशिक विरचिता पूर्णा श्रीगुरुभ्यो नमः श्रीभगवत् रामानुजविरचितं श्रीरङ्गगद्यं चिदचित्परतत्त्वानां तत्त्वयातात्यवेदिने रामानुजाय मुनये नमो मम गरीयसे चिदचित्परतत्त्वानां तत्त्वयातात्यवेदिने रामानुजाय मुनये नमो मम गरीयसे स्वाधीनत्रिविधचेतनाचेतनस्वरूपस्थितिप्रवृत्तिभेदम् क्लेशकर्माद्यशेषदोष संस्पृष्टम् स्वाभाविकाणवधिकातिशयज्ञानबलैश्वर्य वीर्य शक्ति तेजस्सौशील्य वात्सल्यमार्धवार्जव गाम्भीर्य औदार्य चातुर्य स्थैर्य धैर्य शौर्य पराक् क्रमसत्यकामसत्यसङ्कल्पकृतित्वकृतज्ञताद्य सङ्ख्येयकल्याणगुणगणौगमहार्णवम् परब्रह्मभूतम् पुरुषोत्तमम् श्रीरङ्गशायिनम् अस्मत्स्वामिनम् प्रबुद्धनित्यनियाम्य नित्यदास्यैकरसात्मस्वभावोऽहम् तदेकानुभवः तदेकप्रियः परिपूर्णम् भगवन्तम् विशदतमानुभवेण निरन्तरमनुभूय तदनुभवजनिताणवदिकातिशयप्रीतिकारिता शेषावस्तोचिता शेषशेषतैकरतिरूपनित्यकिङ्करो भवाणि स्वात्मनित्यनियम्य नित्यदास्यैकरसात्मस्वभावानुसन्धानपूर्वक भगवदनवधि स्वाम्याद्य किल गुणगणानुभवजनित अनवधिकातिशयप्रीतिकारिताशेषावस्तोचित अशेषशेषतैकरतिरूप नित्यकैकर्यप्राप्त्युपायभूतभक् तदुपाय सम्यग् ज्ञान तदुपाय समीचीनक्रिया तदनुगुण सात्विकतास्तिक्यादि समस्तात्मगुणविहीनः दुरुत्तरानन्त तद्विपर्ययज्ञानक्रियानुभव अनादिपापवासनामकार्णव अन्तर्निमग्नः तिलतैलवद् दारुवक्निवद् दुर्विवेच त्रिगुण क्षणक्षरणस्वभाव अचेतन प्रकृतिव्याप्तिरूपदुरत्यय भगवत् वन्मायातिरोहितस्वप्रकाशः अनाद्य विद्या सञ्चितानन्ताशक्य विस्रंसनकर्मपाशप्रग्रतितः अनागतानन्तकालसमीक्षयापि अदृष्टसन्तारोपायः निखिल श्रीमन्नारायण तव चरणारविन्दयुगलम् शरणमखम् प्रपद्ये एवम् अवस्थितस्यापि अर्थित्वेन मात्रेण परमकारुणिको भगवान् स्वानुभवप्रत्योपनीतैकान्तिकात्यन्तिक नित्यकैङ्कर्यैकरतिरूपनित्यदास्यम् दास्यतीति विश्वासपूर्वकम् भगवन्तम् नित्यकिङ्करताम् प्रार्थये तवानुभूतिसम्भूत प्रीतिकारित दासताम् देहि मे कृपया नाथ न जाने गतिमन्यता सर्वावस्थोचिता शेषशेषतैकरतिस्तव बवेयं पुण्डरीकाक्षत्वमेवैवम् कुरुष्व माम् एवम्भूततत्त्वया तात्म्यावबोधित तदिच्छार्हितस्यापि एतदुच्चारणमात्रावलम्बनेन उच्यमानार्थपरमार्थनिष्टम् मे मणत्वमेवाद्यैव कारय अपार करुणाम्बुदे प्रणतार्तिहर ஆசிரவாத் மகோததி அனவரத்திளூத்த ஜாத்தம சத்தியா சத்யசல் ஆத்தும நாராயண पुरुषोत्तम श्रीरङ्गनाथ ममनाथ नमोऽस्तु ते नमोऽस्तु ते नमोऽस्तु ते इति श्रीभगवद्रामाणु च श्रीरङ्गगद्यं सम्पूर्णं श्रीगुरुभ्यो नमः जयस्कन्दस्तोत्रम् स्कन्दस्तोत्रम् जय देवेन्द्र जकान्त जय मृत्युञ्जयात्मज जय शैलेन्द्र जसूनो जय शम्भुगणावृत जय तारक दर्पघ्न जय विघ्नेश्वरानुज जय देवेन्द्र जमातः जय पङ्कजलोचन जय शङ्करसम्भूत जय पद्मासनार्चित जय दाक्षायणी सूनो जय काशवणोद्भव जय सूनो जय पावक संभव जय पद्मज पद्मजगर्वज्ञ जय वैकुंठ पूजित जय भक्तेष्ट वरद जय भक्तार्ति भक्तार्तिभञ्जन जय भक्त भक्तपराधीन जय भक्तप्रपूजित जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशन जय बुद्धिमतां श्रेष्ठ जय नारद सन्नुत जय भोगीश्वराधीश जय सेवित जय जय वल्ली मनोक जय योग समाराध्य जय सुंदर विग्रह जय सौंद जय वासव वंदित जय षड्भवित जय वेद विदम जय षणुख देवेश जय भो विजयी भव जय षण्मुख देवेश जय भो विजयी भव जय षणुख देवेश जय भो विजयी भव ॐ श्रीवल्लिदेवसेना समेत श्रीसुब्रह्मण्याय नमः ॐ श्रीवल्लीदेवसेना समेत श्रीसुब्रह्मण्याय नमः ॐ श्री वल्लीदेवसेन समेत श्रीसुब्रह्मण्याय नमः इति श्रीजयस्कन्दस्तोत्रम् सम्पूर्णम् श्रीगुरुभ्यो नमः